श्रीसुब्रह्मण्य अष्टोत्तरसदनामावली ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुगाय नमः ॐ पालनेत्रसुदाय नमः ॐ प्रभवे नमः ॐ पिङ्गळाय नमः ॐ कृतिकासूनवे नमः ॐ शिकिवाहनाय नमः ॐ दुषक्भुजाय नमः ॐ दुशन्नेत्राय नमः ॐ शक्तिधराय नमः ॐ पिशिताशप्रभञ्जनाय नमः ॐ तारकासुरसंहाराय नमः ॐ रक्षोबलविमर्तनाय नमः ॐ मय नमः ॐ प्रमत्ताय नमः ॐ उन्मत्ताय नमः सुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्राज्ञाय नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः सेनान्यै नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गणस्वामिनेन्न ॐ नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः ॐ अक्षोभ्याय नमः ॐ पार्वतिप्रियनन्दनाय नमः ॐ गङ्गासुधाय नमः ॐ शत्पूथाय नमः ॐ आय नमः ॐ पावकात्मजाय नमः ॐ जृम्बाय नमः ॐ प्रजृम्बाय नमः ॐ उजृम्बाय नमः ॐ कमलासनसंस्तुताय नमः ॐ एकवर्णाय नमः ॐ द्विवर्णाय नमः ॐ त्रिवर्णाय नमः ॐ सुमनोहराय नमः ॐ चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ अहस्पतये नमः ॐ अग्निगर्भाय नमः ॐ शमीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिग्ने नमः ॐ हरित्वर्णाय नमः ॐ शुभकराय नमः ॐ वटवे नमः ॐ वटुवेश्प्रते नमः ॐ पूष्णे नमः ॐ गबस्तये नमः ॐ कहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलातराय नमः ॐ मायातराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ शङ्करात्मजाय नमः ॐ विश्वयोनये नमः ॐ अमेयात्मने नमः तेजोनिदये नमः ॐ अनामयाय नमः ॐ परमेष्टिने नमः ॐ परब्रह्मणे नमः ॐ वेदगर्भाय नमः ॐ विराट्सुदाय नमः ॐ पुलिन्दकन्याभर्त्रे नमः ॐ महासारस्वतप्रदाय नमः ॐ आश्रिदाखिलदात्रे नमः ॐ शोरग्नाय नमः ॐ रोगनाशनाय नमः ॐ आनन्दमूर्तये नमः आनन्दाय नमः ॐ शिखण्डिकृतकेतनाय नमः डम्बाय नमः ॐ परमडम्बाय नमः ॐ महाडम्बाय नमः ॐ वृषाकये नमः ॐ कारणोपातदेहाय नमः ॐ कारणातीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः ॐ प्राणायामपरायणाय नमः ॐ वृत्तहन्द्रे नमः ॐ वीरक्नाय नमः ॐ रक्तश्यामकलाय नमः ॐ महत्ते नमः सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ प्रीताय नमः ॐ ब्रह्मण्याय नमः ॐ ब्राह्मणप्रियाय नमः ॐ वंशवृद्धिकराय नमः ॐ वेदवेद्याय नमः ॐ अक्षयबलप्रदाय நாமாஹ இது ஸ்ரீ சுப்பிரமணிய சுவாமி அஷ்டோத்திர சதநாமாவளி சமாப்தம் வெற்றிவேல் முருகனுக்கு அரோகரா